चंद्रशेखर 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 पाहि मां चंद्रशेखर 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 रक्ष माम् रत्नसानुशरासनं रजताद्रिशृङ्गनिकेतनं शिञ्जिनीकृतपन्नगेश्वरमच्युतानलसायकम् क्षिप्रदग्धपुरत्रयं त्रिदिशालयैरभिवन्दितं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः पञ्चपादपपुष्पगन्धिपदाम्बुजद्वयशोभितं भाललोचन जातपावकदग्धमन्मथ विग्रहम् भस्मदिग्धकलेवरं भवनाशनं भवमव्ययं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मम किं करिष्यति वै यमः मम किं करिष्यति वै यमः मत्तवारणमुख्यचरमकृतोत्तरीय मनोहरं पङ्कजासन पद्मलोचन पूजिताङ्घ्रिसरोरुहम् देवसिन्धुतरङ्गशीकर सिक्त शीतजटादरं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः मम किं करिष्यति वै यमः मम किं करिष्यति वै यमः कुण्डलीकृत कुण्डलीश्वर कुण्डलं वृषवाहनं नारदादिमुनीश्वरस्तुत वैभवं भुवनेश्वरम् अन्धकान्तकमाश्रितामरपादकं शमनान्तकं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः करिष्यति वै यमः किं करिष्यति वै यमः यक्षराजसखं भगाक्षहरं भुजङ्गविभूषणं शैलराजसुता परिष्कृतचारुवामकलेवरम् कश्विडनीलगलं परश्वथधारिणं मृगधारिणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः भेषजं भवरोगिणामखिलापदामपहारिणं दक्षयज्ञविनाशनं त्रिगुणात्मकं त्रिविलोचनं मुक्तिफलप्रददं सकलागसङ्घनिबर्हणं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः किं करिष्यति वै यमः किं करिष्यति वै यमः भक्तवत्सलमर्चितं निधिमक्षयं हरिदम्बरं सर्वभूतपतिं परात्परं प्रमेयमनामयम् सोमवारिदभूताशन सोमपानिलल्काकृतिं चन्द्रशेखरमाश्रये मम किं करिष्यति वै यमः विश्वसृष्टिविधायिनं पुनरेव पालनतत्परं संहरन्तमथ प्रपञ्चमशेषलोकनिवासिनं क्रीडयन्तमहर्निशं गणनाथयूथ समाकुल